त्वयि दत्तहृदे तदैव देव्यै त्वयि दत्तहृदे तदैव देव्यै त्रिदशेन्द्रो मणिपीठिकां व्यतारीत् त्रिदशेन्द्रो मणिपीठिकां व्यतारीत् सकलोपहृताभिषेचनीयैः सकलोपहृताभिषेचनीयैः ऋषयस्तां श्रुतिकीर्भिः अभ्यषिञ्चन् ऋषयस्तां श्रुतिगीर्भिः अभ्यषिञ्चन्. Now again let us repeat line by line slowly. त्वयि दत्तहृदे तदैव देव्यै त्वयि दत्तहृदे तदैव देव्यै त्रिदशेन्द्रो मणिपीठिकां व्यतारीत् त्रिदशेन्द्रो मणिपीठिकां व्यतारीत् सकलोपहृताभिषेचनीयैः सकलोपहृताभिषेचनीयैः ऋषयस्तां श्रुतिकीर्भिः अभ्यषिञ्चन् ऋषयस्तां श्रुतिगीर्भिः अभ्यषिञ्चन्. Now let us sing the full sloka slowly. त्वयि दत्तहृदे तदैव देव्यै त्रिदशेन्द्रो मणिपीठिकां व्यतारीत् सकलोपहृताभिषेचनीयैः ऋषयस्तां श्रुतिगीर्भिः अभ्यषिञ्चन्. Now let us repeat the full sloka slowly. त्वयि दत्तहृदे तदैव देव्यै त्रिदशेन्द्रो मणिपीठिकां व्यतारीत् सकलोपहृताभिषेचनीयैः ऋषयस्तां श्रुतिगीर्भिः अभ्यषिञ्चन्. Now let us practice how we should sing in the Parayanams. This version will be little bit faster, okay? त्वयि दत्तहृदे तदैव देव्यै त्रिदशेन्द्रो मणिपीठिकां व्यतारीत् सकलोपहृताभिषेचनीयैः ऋषयस्तां श्रुतिगीर्भिः अभ्यषिञ्चन्. सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द. कृष्ण गुरुवायूरप्पा चरणम्.